ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषु शिवतमा शिवं बभूवते धनुः। शिवाशरव्या यातवतया नो रुद्रमृडया। या ते रुद्रशिवा तनोरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरिधृताङ्कुरुमाह्योऽन्ते पुरुषं जगत् शिवेन वचता त्वागिरिशाच्छावदामसे। यथा नः सर्वमिज्जगत यक्ष्मको सुमना असत्। अद्य वोचदधि भक्ता प्रथमो देव्याभिषक। अहेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। अतो यस्ताम्रो अरुणौ तु बभ्रुः मङ्गलः। ये चैमागो रुद्राभिददिक्षु श्रुता सह त्रिजा वैशाखो हेडयेमहे। असो यावतर्पदिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि दृष्ट्वा मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे। अथो ये अस्ति तत्त्वा नो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोर्ज्याम्। याश्च ते हस्तैषवपराता भगवो वपा। अवतत्य धनुस्तगुं सहस्राक्ष च ते शुधे। निशीर्यशल्यानां मुखा शिवो नः समना भवा। विज्यन् धनकपर्दिनो विशल्यो बाणवागुं उता। अनेशन्नस्येषव आभरस्य निषङ्गथे। या ते हेतर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्ताय धायानाथताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतुरस्मान् वृणक्तु विश्वतः। अथो यैष दत्तवारे अस्मन्निधे हितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमः वृक्षेभ्यः हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशेपते पथेनां पतये नमो नमो बभ्रजाय विव्याधिनानां पतये नमो नमो हरिकेशाय उपवीतने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायोषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्पीनां पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने धीमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकावेभ्यो जिघागुंसद्भ्यो विष्णुतां पतये नमो नमो समद्भ्यो नक्तञ्जरद्भ्यो प्रकृन्तानां पतये नमो नमो विष्णीषणे गिरिचराय कुलञ्चानां पतये नमो नमः यशमद्भ्यो धन्वाविद्भ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यः विसृजद्भ्यश्च वो नमो नमः अस्यद्भ्यः विद्यद्भ्यश्च वो नमो नमः आसेनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यः अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यः विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुणहतेभ्यश्च वो नमो नमः गुत्सेभ्यः गुत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यः व्रातपतिभ्यश्च वो नमो नमः गणेभ्यः गणपतिभ्यश्च वो नमो नमः विरूपेभ्यः विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षद्भ्यः रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः यशकृद्भ्यः धन्वकृद्भ्यश्च वो नमो नमः मृगेभ्यः श्वनेभ्यश्च वो नमो नमः अश्वभ्यः शवतिभ्यश्च वो नमः
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शतकण्ठाय च नमः कपद्ने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्टाय च नमो मेढिट्टमाय च यजुमते च नमो ह्रस्वाय च वामनाय च नमः बृहते च वृषीयते च नमः वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च स्वन्याय च नमः स्रोतस्याय च दीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च अपकल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रचर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुचेनाय च आशुरथाय च नमः शूराय च विभिन्दते च नमो वर्मिने च वरोधने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च धिमते च नमः तीक्ष्णे च वे च दिने च नमः स्वायुधाय च धन्वने च नमः धृत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च धृत्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमः वर्ष्याय च नमः मेघ्याय च विद्युद्याय च नमः ईध्र्याय च तप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे विधाय च दूरे विधाय च नमो हन्त्रे च हनीयते च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किकुंशलाय च क्षयनाय च नमः कवर्धने च पुलस्तये च नमः गोष्ठ्याय च रुक्याय च नमः स्थल्प्याय च गेक्याय च नमः काट्याय च कक्वरेष्ठाय च नमः कृतञ्याय च नवेष्भ्याय च नमः पागुन्तव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च वर्णछद्याय च नमः अपगुरमानाय च भिघ्नते च नमः आख्यते च प्रख्यते च नमः वक्किरिकेभ्यो देवानागो हृदयेभ्यो नमः विक्षीणकेभ्यो नमः विजन्वत्केभ्यो नमः निरहतेभ्यो नमामि वत्केभ्यः द्रावेन्धपदे दरिद्रनीललोहिता येषां पुरुषाणामेषां पशूनामाभेर्मारो मोहेषां किञ्चनाममत या ते रुद्रशिवातनो शिवा विश्वाः भेजजे शिवा रुद्रस्य भेजजे तया न मृडजीवते इमागो रुद्राय सवते कपर्दिने क्षेद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्यपदे चतुष्पदे विष्णुं पुष्टं ग्रामे अस्मिन्ननाचरं मृडानो रुद्रोतनोमय सुकृतक्षेद्वीराय नमसा विधेमते इच्छञ्जयाश्चमनुराय जय पिता सदश्याम तव रुद्रप्रणेतौ मानो महान्तमुतमानोर्भकं मानोक्षन्तमुतमानोक्षितं मानवधे पितरं मोदमातरं प्रियामाणस्तनुवा रुद्रेरिषः मानस्तोकेतनये मान आयुषमानो गोचमानो अश्वेश्वरेरिषः वीरान्मानो रुद्रभामितावधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नो तपोरिषघ्ने क्षेद्वीराय सुम्नमस्मेते अस्तु रक्षाचनोऽधिजदेव ब्रूक्यथा च नः शर्म यच्छद्विवरहाः स्तुहि श्रुतङ्गर्तसंयवानं मृगन्न भेमोपहद्मुग्रं रुडाचरित्रे रुद्रस्तवानोऽन्यन्ते अस्मिन्निव पन्तसेनाः वरुणो रुद्रस्य हेतुर्वृण्णक्तबलित्यजत्यधर्मधरघायोः अवस्थिरां भगवद्भ्यस्तनशुमेध्वस्तकायतनयाय मृडया मेढट्टमशवतमशिवोनत्समना भव परमे वृक्ष आयुधन्यधाय कृत्यं वदानाचरविनाकं बिभ्रदागहे विकृतविलाहितनमस्ते अस्तु भगवः व्यासे सहस्रगुं हेतयोन्यमस्मिन्निव पन्तताः सहस्राणि सहस्रधा बाहवस्तव हेतयः तासामीशा न भगवपराजे नामघा कृते सहस्राणि सहस्रश ये रुद्रादिभौम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसे अस्मिन्महत्यर्णवेऽन्तरिक्षे भवाधे नीलग्रीवाचितकण्ठाः शर्वाधाक्षमाचराः नीलग्रीवाचितकण्ठादिवगो रुद्रापश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशखातकपर्दिनः ये अह्ने च वैविध्यन्ति पात्रेषु पिबत जनान् ये पथाम्बधिरक्षयैलवृथा यव्यथः ये तीर्थानि प्रचरन्ति सृगावन्तोऽनुषङ्गिनः य एतावन्तश्च भूयागुन्तश्च दिशा रुद्रावितस्थिरे तेषागुं सहस्रयोजने वसन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातावरुषमिषवस्तेभ्यो दश प्रायेर्दश दक्षिणा दश प्रदे चेर्दशोते चेर्दशोध्वास्तेभ्य नमस्ते नामृयन्तु ते यन्द्रिष्मयश्च नो ज्येष्ठितं भोजं भेदधामे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राड्य अप्सयोषधेश यो रुद्रो विश्वाभवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयुतं भाषा मृत्योमर्त्याय हन्तवे तानि यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरद्रुद्रमा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवम्